ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्य संशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णं ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्य संशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णं ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो
मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्य संशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णं ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्य संशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णं ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः
अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णं ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णं ॐ अस्य श्री अंगारक महामंत्रस्य गौतम ऋषिः अनुष्ठुप छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारक मंत्र जपे विनियोगः ध्यानम् रक्तमाल्यांबरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टैः कर्ता च हर्ता च सर्वदेशैश्च पूजितः एतानि कुञ्जनामानि नित्यं यः प्रयतः पठेत ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः ॐ ऋणमोचन अंगारकस्तोत्रं संपूर्णम्।